ॐ जातवेदसे सुनवाम सोममरातीयतो निदहाति वेदः स नः परुषदति दयानव्यो अस्मां त्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला नवुर्वी भव तोकायतनयाय संयोहुः विश्वानिनो दुर्गः जातवेदो सिन्धुं न वावादुरितादिवर्षि अग्ने अत्रिपन्मनसा गृणानो अस्माकं भोज्यविता तनूनां पृतनाजितगं सहमानमुग्रमग्निगं हुवेम परमात्पदस्तात् स नः परुषदति दुर्गाणि विश्वायोः विश्वानिनो दुर्गः जातवेदो सिन्धुं न वावादुरितादिवर्षि अग्ने अस्ति पन्मनसा गृणानो अस्माकं भोज्यविता तनूनां पृतनाजितगं सहमानमुग्रमग्निगं हुवेम परमात्पदस्तात् स नः परुषदति दुर्गाणि विश्वा अक्षामद्देवो अतिदुरिताच्चग्निः प्रत्नोषिकमिज्यो अध्वरेषु सनाच होत नव्यत्सत्सी स्वां च अग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमैजो निषिक्तं तवेन्द्र विष्णुरनुसञ्चरेम नाकस्य पृष्ठमपि संविसानो ॐ वैष्णवीं लोक इहमादयं तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ